दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् सदा शिव भवान् स्मृतः क्षणिकतोऽपि सर्वार्थिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्टजन्मा सदा चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम् नृकण्डुतनयम् पुरा शमनपाशसम्पीडितम् यदीयपदपङ्कजम् शरणमेवावापस्वकम् निहत्य यमुनाग्रजम् शिततमत्रिशूलेन तम् चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् उमासखचिदात्मकम् तव तु दिव्यरूपम् विभो हृदन्तरनिविष्टमहमपारयन् वीक्षितुम् उदैव विचरन् बहिर्जपनयम् सकालम् कदा चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् विमृश्य मयि किल्बिषान् अवधुनोत्ययम् नार्हति प्रकाममतिदुष्टधीः मम पदाब्जयो संसृजम् इति क्षिपसि चेत्प्रभो कमुपयामि भीतस्त्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् जनाः कतिकतित्रिगो सकलवेदसारात्मकम् पुरातनजनकृते सुकृतवञ्चयैस्त्वाम् किल समर्च्य कृतिनो न किम् दुरितकृत्कथम् त्वामहम् चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् पतञ्जलितपः फलम् मुनिजनौघजीवातुकम् प्रपन्नजनकल्पकम् विधिहृदब्जसंवासिनम् सुपूजितमहर्निशम् श्रुतिपथैकनिष्ठैर्द्विजैः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् डमरुकमृगरोचेष्केशरोचिष्णुपाणिः दरहसितविरजन् मञ्जुळास्याम्बुजश्रीः दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् मयि भूभुजाम् भवतु हर्षपूरस्वतः।